तत् सत्वनानां मामकानां मनागुंसि पुत्रभृतहन्वादिनां वादिनानयुध रथाना जयतां थजन्तु गोकास्माकमिन्द्रं समृतेषु ध्वजेस्माकं या अस्माकयां पिकवस्ता जयन्तस्माकवीर उतरे भवन त्वस्माउ देवावतावसु अवेषु अमेकां चीतं प्रति लोभयन्ति गृहाणां जयानयो पवे परेहि अभिप्रेहि निर्दहितु शोकरन्ध देहिना मित्रासतम् मसां सचन्तां अवसृष्ट परापद सर्वयं ब्रह्म सगुं सीते गच्छ विद्वान् प्रपद्यस्वः मामिथा काञ्चनो शिख प्रेता जयता इन्द्रो सर्वं रक्षतु योग्रव सन्तु बाहो न धृखया जथा सता सौयास् तेन मरुतो परेखां भयति